प्रकृतिभावः प्रारभ्यते। प्रकृतिरभावः इत्यस्य स्वरूपेण अवस्थानं प्रकृतिभावः, स्वभावेन अवस्थितिर्या भवति सा एव स्थितिः प्रकृतिभावत्वेन प्रकृतिभावशब्देन उच्यते। अतः तस्याम् अवस्थायां यत्किमपि प्राप्नोति प्राप्तं वा भवति तत्सर्वं निषिध्यते। अथ च यथावत् प्रयोगाः भवन्ति इति कृत्वा अयम् इदानीं विषयः प्रतिपाद्यते। सूत्रमस्ति प्लुतप्रक्रियाश्च नित्यम्। प्लुतश्च प्लुताश्च प्रक्रियाश्च इति प्लुतप्रक्रियाः इति प्रथमैकवचनान्तम् एकं पदं वर्तते। अचि इति सप्तम्यैकवचनान्तं द्वितीयं पदं वर्तते। नित्यम् इति तृतीयं प्रथमैकवचनान्तं पदं वर्तते। आहत्य पदत्रयात्मकम् एतत् सूत्रम्। अत्र अस्य सूत्रस्य अर्थं लिखन् ग्रन्थकारः ब्रवीति प्लुताः प्रक्रियाश्च वक्ष्यन्ते। प्लुताः इत्यस्य प्लुत् संज्ञकाः, प्रक्रिया इत्यस्य प्रक्रिय संज्ञकाः अग्रे वक्ष्यन्ते। अग्रे एतेषाम् उल्लेखः भविष्यति। ते अचिपरे नित्यं प्रकृत्याशुः। ते के? प्लुत संज्ञकाः, प्रक्रिय संज्ञकाः ये सन्ति ते प्रकृतिभावं प्राप्नुवन्ति। कदा? अचि उत्तरे सत्याम्। अतः नित्यं प्रकृत्याशुः तत्रापि नित्यत्वम् अर्थात् इतः प्राक् सूत्रमेकम् आगतं प्रकृतिभाव साधकं, पाक्षिकत्वेन प्रकृतिभाव साधकं सूत्रम् आगतम् आसीत्। सर्वत्र विभाषा गोः, तत्र विभाषा इति पदम् आसीत्। अथ च वैकल्पिकेन प्रकृतिभावं तत् सूत्रं सास्ति। अतः विभाषायाः प्रकरणम् आगतम् आसीत्। अतः सूत्रेऽस्मिन् ग्रन्थकारेण नित्यम् इति प्रयोगस्य आवश्यकता अनुभूता एवं प्रतीयते इति कश्चित् प्रतीयमानो अर्थः। परन्तु नैवम् अस्ति। नित्यम् इत्यस्य कश्चित् अन्यः एव अभिप्रायः वर्तते इति स्वयमेव ग्रन्थकारः अग्रे वदिष्यति। अस्य सूत्रस्य उदाहरणं वर्तते। एहि कृष्णो अत्र गौश्चरति। एहि कृष्णो अत्र गौश्चरति। अत्र कृष्ण अग्रे अत्र इत्यस्याम् अवस्थायाम् अग्रिमम् एकं सूत्रं वर्तते। वाक्यस्य टे पुलुतः उदात्तः। अथ च प्लुतप्रक्रियाच नित्यम् इत्यस्य सूत्रस्य प्रवृत्तिर् यथा भवेत् एतदर्थम् अत्र वाक्यस्य टेः पुलुतः आवश्यकः। स च पुलुतः वाक्यस्य टे पुलुतः उदात्तः इति एकं सूत्रं वर्तते। अथ च तदनन्तरं सूत्रमस्ति दूरात् धूते च। दूरात् संबोधने
यद् वाक्यं तस्य टे प्लुतो भवति इति तस्य सूत्रस्य अर्थः। अतः कश्चित् कृष्णम् आह्वयति, काचित् गोपी कृष्णम् आह्वयति, एहि कृष्ण। सा गोपी दूरे तिष्ठति, दूरादेव कृष्णं तत्र कृष्णाय वदति एकं वाक्यं, एहि कृष्ण इति। अत्र गौश्चरति। तर्हि एहि कृष्ण इत्यत्र एहि कृष्ण इति वाक्यं वर्तते, दूरात् सम्बोधने प्रयुज्यमानम् अस्ति। अतः अस्य वाक्यस्य टी संज्ञकः अचोन्त्यादि टी इत्यनेन सूत्रेण णकारोत्तरवर्तिनः अकारस्य टी संज्ञायां जातायां तस्य एव प्लुतः कृते सति अग्रे वर्तते अत्र गौश्चरति। अग्रेपि अत्र इत्यत्र शब्दस्य यो हि अकारः वर्णः वर्तते स अच् प्रत्याहारे समायाति। अतः अचि उत्तरे सत्याम् अचे अचि उत्तरे सति अत्र अकस्वर्णे दीर्घ इत्यनेन सूत्रेण अत्र दीर्घ प्राप्नोति। तं प्रवाद्य सूत्रमेतत् प्रवर्तते प्लुतप्रक्रियानित्यम्। यत् प्लुत संज्ञकाः प्रकृति संज्ञकाः अचि परे सति प्रकृति भावं प्राप्नुवन्ति। अर्थात तत्र यो हि सवर्ण दीर्घ प्राप्नोति सः अत्र न प्रवृत्तिम् अर्हति, तस्य प्रवृत्तिर्न भविष्यति। अनेन सूत्रेण अत्र अस्याम् अवस्थायां प्रकृतिभावः जातः। एवमेव द्वितीयम् उदाहरणं वर्तते। एतद् उदाहरणं तु प्लुत संज्ञकस्य वर्तते। द्वितीयम् उदाहरणं वर्तते हरि एतौ इति। हरि अग्रे एतौ इत्यस्याम् अवस्थायाम् एको यणचि इत्यनेन सूत्रेण यण् प्राप्नोति। अत्र हरि इति शब्दः प्रगृह्य संज्ञकः वर्तते। ईदुदे द्विवचनं प्रगृह्यम् इति सूत्रात् ईदन्तं यत् द्विवचनं तत् प्रगृह्य संज्ञकं भवति। अतः अस्य हरि शब्दस्य ईकारान्तस्य द्विवचनत्वात् प्रगृह्य संज्ञा जाता अत्र अस्मिन् प्रयोगे। हरि इति प्रगृह्य संज्ञकं पदं जातं। ततः एतौ इति अच् उत्तरे वर्तते। अतः अत्रापि गोणिचि इत्यनेन सूत्रेण प्राप्तं यणादेशं नैतत् सूत्रं प्रवर्तयति, अपि तु अत्र अनेन सूत्रेण प्रकृतिभावः जातः। प्रकृतिभावानन्तरं पुनः तत्र यणादेश आदिकं न भवति। अन्यथा प्रकृतिभावस्य स्थितिर्स्तावत् तत्र चिन्तनीया भविष्यति। अतः अत्र प्रकृतिभावोऽपि न भवति, अत्र यणादेशोऽपि न भवति। प्रकृतिभावे सति हरि एतौ इत्येव प्रयोगस्थितिर्जायते। पुनः ग्रन्थकारः अग्रे लिखति नित्यम् इति किम्? गुरुजी, इत्यस्य का आवश्यकता? गुरुजी, काचित् जिज्ञासा। हाँ, मुझे कृष्ण ही कृष्ण, ये कृष्ण भगवान कृष्ण यदि भगवान कृष्ण भवति यही कृष्ण अत्र गोश्चरति। यदि ये भगवान कृष्ण होती तो जात्या कृष्ण शूद्र अशूद्रो वा नायम् अनन्तरं चर्चां करिष्यामः।
अच्छा अच्छा, ठीक है ठीक है ठीक है जी। इदानीं नहीं, ये माने अयम कृष्ण शूद्र अशूद्रो वा? हाँ अनन्तरम् अनन्तरम् एषा चर्चा पृथक् करणीया। अत्र व्याकरणस्य कक्षा वर्तते। हाँ, ठीक है ना। अतः न पश्चात सूत्र आगच्छति न शूद्रे अशूद्रे। आमामां तत्सर्वम् आगमिष्यति। ठीक है इदानीम् इदानीं तावत् अत्र प्रसङ्गे एव ठीक है जी। आगच्छामः। क्षम्यतां हा हा क्षम्यतां। हा हा जिज्ञासा जाता। सा चर्चा पृथक् अस्ति। अनन्तरं तस्य चर्चां पृथक् रूपेण करिष्यामः। इदानीं प्रक्रियावस्था वर्तते। अस्तु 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 प्रक्रियामेव अस्तु साधयामः। अस्तु क्षम्यताम्। आमामाम्। तर्हि अत्र नित्यम् इति किम् इति ग्रन्थकारः पृच्छति। नित्यम् इति पदस्य कोऽर्थः, किमर्थं नित्यम् इति पदस्य आवश्यकता? तदा ग्रन्थकारः एकां पङ्क्तिं लिखति। हरि एतौ इत्यादा वयमेव प्रकृतिभावो यथा स्यात् इको सवर्णे इति ह्रस्वसमुचितो मा भूत्। पश्यन्तु ग्रन्थकारः केन प्रकारेण अत्र नित्यं किम् इति प्रश्नस्य उत्तरं ददाति। हरि एतौ इत्यस्याम् अवस्थायां न केवलम् इकोणचित्तेन सूत्रेण यणादेशः प्राप्नोति, अपि तु इको सवर्णे साकल्यस्य ह्रस्वश्च इत्यनेन सूत्रेण ह्रस्व समुचितः प्रकृतिभावो अपि प्राप्नोति। तत् तस्य प्रकृतिभावस्य सोऽपि तदपि सूत्रं प्रकृतिभावमेव अपि सास्ति, परन्तु तत् प्रकृतिभावस्वरूपं वर्तते पाक्षिकम्। अत्र च पृथक्प्रक्रियाजनित्यम् एतदपि सूत्रं प्रकृतिभावं सास्ति, परन्तु अत्र स्थितिर्वर्तते नित्यं प्रकृतिभावः यथा भवेत्। अर्थात् अत्र वैकल्पिकं पाक्षिकं स्वरूपं न समागच्छेत्, एतदर्थम् अत्र नित्यग्रहणं करोति इति ग्रन्थकारस्य अभिप्रायः। सूत्रकारस्य तादृशम् अभिप्रायम् अत्र प्रस्तौति यत् हरियेतौ इत्यादा वयमेव प्रकृतिभावो यथा स्यात्, अयम् एव प्रकृतिभावो यथा स्यात्, सः ह्रस्वसमुचितः प्रकृतिभावो न भवेत्। ह्रस्वसमुचितः प्रकृतिभावः केन सूत्रेण क्रियते? इको सवर्णे साकल्यस्य ह्रस्वश्च। अतः तादृशं स्वरूपम् अत्र न भवेत् इति एतदर्थं नित्यमेव प्रकृतिभावो यथा भवेत्, एतदर्थं नित्यग्रहणं कृतम् इति ग्रन्थकारः मूले एषा पङ्क्तिः लिखितवान्। अस्तु, अयं ग्रन्थः इदानीं सम्प्राप्तः अथ च पठितः अस्माभिः। इदानीम् अग्रे चलामः। अत्र यत् किमपि वक्तव्यम् अस्ति तत् सामान्यमेव वर्तते। तद् वक्तव्यम् इदमासीत् यत् सूत्रमेतत् प्रकृतिभाव साधकं यत् सूत्रं वर्तते, पृथक्प्रक्रियाजनित्यम् इति सूत्रम्। इतः सूत्रात् इत्यस्मात् सूत्रात् प्राक् पूर्वं प्लुत् विधायकं सूत्रं प्रकृतिसंज्ञा विधायकं सूत्रं प्रदेयम्। तेन प्लुत विधायक सूत्रस्य यतोहि प्लुत संज्ञकस्य एव प्रतिभावं सूत्रमेतत् सास्ति, अतः पूर्वं प्लुत विधायकं सूत्रं किमिति जिज्ञासा जायते। अतः ग्रन्थकारेण अत्र पूर्वं प्लुत विधायकं सूत्रमेव लेखनीयम्। अथ च प्रकृतिसंज्ञा विधायकं यत् सूत्रं वर्तते तत् सूत्रमेव पूर्वं लेखनीयम्, येन ये छात्राः अल्प कोमलमतयः वर्तन्ते ते न जानन्ति यत् प्रकृतिसंज्ञा केन सूत्रेण क्रियते। इदानीं यावत् प्रकृतिसंज्ञा विधायकं किमपि सूत्रमपि नागतं, नापि प्लुत विधायकं सूत्रं किमपि आगतं। प्लुत संज्ञा येन सूत्रेण क्रियते तत् सूत्रं तु आगतं,
प्लुतं प्लुतस्य किं स्वरूपं प्लुतः इत्यनेन किम् इति तु अस्माभिः ज्ञातं, परन्तु प्लुत विधायकं सूत्रं यत् भवेत् दूराद्धूते चेत् सूत्रं यत् अस्ति तत् सूत्रम् आदौ लेखनीयं। तदनन्तरं प्लुत् संज्ञकस्य ज्ञानानन्तरं प्रकृति संज्ञकस्य ज्ञानानन्तरं प्रकृतिभावस्य कार्यस्य सिद्धिर् करणीया। यतोहि इदानीं यावत् अनेन ग्रन्थकारेण पूर्वं वृद्धिसंज्ञा गुणसंज्ञा प्रतिपादिता, तदनन्तरं वृद्धिसंज्ञा विधायकं गुणसंज्ञा विधायकं सूत्रं प्रस्तुतं। तद्वदेव अत्रापि पूर्वं प्रकृतिसंज्ञा विधायकं सूत्रम् आनेतव्यं, प्लुत विधायकं सूत्रम् आनेतव्यं, तदनन्तरं प्रकृतिभावस्य चर्चा करणीया आसीत्। परन्तु कथम् एतत् न कृतवान् ग्रन्थकारः? अत्र मूलरूपेण नित्यम् इति पदमेव वर्तते। नित्यं यत् पदम् अस्ति तस्य एव कारणं तस्मादेव कारणात् सूत्रमेतत् आदौ प्रस्तौति। यतोहि इतः अस्मात् सूत्रात् प्राक् सर्वत्र विभाषागो इति सूत्रं वैकल्पिक विधायकं प्रकृति भाव विधायकं सूत्रम् आगतम्। अथ च एतत् सूत्रानन्तरं पुनः प्रकृति भाव विधायकं सूत्रमेव वर्तते। कश्चित् अष्टाध्यायी क्रमः अपि अस्ति। अतः सूत्रमेतत् पूर्वम् आनेति। प्रकृति संज्ञा विधायकस्य सूत्रस्य प्लुत विधायकस्य सूत्रस्य आदौ तस्य चर्चां न करोति एवं प्रतीयते। एतद् वक्तव्यमासीत्, परन्तु भवद्भिः ज्ञातमेव स्यात् सर्वम्, अतः मया विशेषरूपेण चर्चा अस्य न कृता। अस्तु, पुनः अत्र ह्रस्वसमुच्चितस्य प्रकृतिभावस्य चर्चा आगता। अतः ह्रस्वसमुच्चित प्रकृतिभावः केन सूत्रेण क्रियते? अतः सूत्रम् अग्रे वर्तते। एको सवर्णे साकल्यस्य ह्रस्वश्च। इकः इति षष्ठ्यन्तम्, असवर्णे इति सप्तम्येकवचनान्तं, साकल्यस्य इति षष्ठ्येकवचनान्तं, ह्रस्वः इति प्रथमैकवचनान्तं, च इति अव्ययपदम् आहत्य पञ्चपदात्मकं सूत्रमेतत् वर्तते। अस्मिन् सूत्रे एङः पदान्तात् इत्यतः पदान्तात् इति पदम् अपि अनुवर्तते। तच्च पदान्तात् इति पञ्चम्यन्तं पदम् अत्र षष्ठ्यन्ततया विपरिणम्यते। कार्यवशात् विभक्तेर्विपरिणामो भवति। प्लुतप्रक्रियाचनित्यम् इति सूत्रात् अचि इति पदम् अनुवर्तते। अतः सामान्यतया पदान्तस्य इकः असवर्णे अचि परे ह्रस्वः स्यात् इति एकं वाक्यं पूर्वम् एकं वाक्यम् एतत् संजातमस्ति, यत् पदान्तस्य इकः असवर्णे अचि परे ह्रस्वः स्यात् इति एकं वाक्यम्। द्वितीयं वाक्यं वर्तते चकारात् च इत्यनेन द्वितीयं वाक्यं सम्पद्यते। तत्र चकारात् प्रकृत्यान्तः पादं सूत्रात् प्रकृत्या इति पदम् अनुवर्तते। तत्रापि ह्रस्वः इति सम्बध्यते। अतः उक्तः ह्रस्वः प्रकृत्या स्वभावेन अवतिष्ठते इति द्वितीयं वाक्यं संजातम्। उक्तः ह्रस्वः, कः ह्रस्वः उक्तः? पदान्तस्य इकः असवर्णे अचि परे यो हि ह्रस्वः उक्तः सः ह्रस्वः अत्र प्रकृत्या स्वभावेन अवतिष्ठते इति वाक्यान्तरम् आश्रित्य ग्रन्थकारः मूले लिखति। इको सवर्णे साकल्यस्य ह्रस्वश्चेत् सूत्रस्य अर्थं लिखति। अत्र ह्रस्व विधान पदान्ता इको असवर्णे चि परे प्रकृत्या स्युर् ह्रस्वश्च वा।
अत्र मूले एवं लिखितं दृश्यते यत् सूत्रमेतत् प्रकृतिभावं मुख्यरूपेण शास्ति। ह्रस्वश्च वा इति द्वितीयं वाक्यं, परन्तु वस्तुतः पदान्तस्य इकः असवर्णे अचिपरे ह्रस्वो भवति। आदौ ह्रस्वो भवति, तदनन्तरं यः ह्रस्वः जातः तस्य एव प्रकृतिभावः अनेन सूत्रेण क्रियते। तर्हि अत्र यो हि प्रकृतिभावः सः ह्रस्वसमुच्चितः प्रकृतिभावः, ह्रस्वसमुच्चितः प्रकृतिभावः इति वक्तुं शक्यते। अतः सूत्रमेतत् ह्रस्वसमुच्चित प्रकृतिभावं शास्ति। पूर्वं ह्रस्वविधानं, तदनन्तरं तत्र प्रकृतिभावः। अत्र ह्रस्वविधि सामर्थ्यादेव प्रकृतिभावे सिद्धे तदनुकर्षणार्थः चकारो न कर्तव्यः इति भाष्ये स्थितम्। अत्र ग्रंथकारः पंक्तिं लिखति यत् सूत्रेऽस्मिन् इको सवर्णे ह्रस्व साकल्यस्य ह्रस्वः एतदेव स्वरूपं भवेत् सूत्रस्यास्य। चकारग्रहणं न कर्तव्यम्। साकल्यस्य मते ह्रस्वः भवति, अन्यस्य मते न भवति। आहत्य अत्र पाक्षिकः ह्रस्वः इति अर्थः स्वयमेव आगमिष्यति। तत्र चकारग्रहणं चकारेण तत्र प्रकृत्या इति पदस्य अनुवृत्तिं कृत्वा यो हि अर्थः यद् ह्रस्वः यः जातः तस्य प्रकृतिभावो भवेदिति, तदर्थं चकारग्रहणस्य आवश्यकता नास्ति। कथं नास्ति आवश्यकता? यतोहि अत्र ह्रस्व विधान व्यर्थं भविष्यति। ह्रस्वस्य विधानम् एव व्यर्थताम् आगमिष्यति। यदि ह्रस्वानन्तरमपि प्रकृतिभावः न जातः तर्हि ह्रस्वविधानस्य किं फलम्? ह्रस्वविधानं व्यर्थं भविष्यति। तद् व्यर्थीभूय ज्ञापयिष्यति यद् ह्रस्वविधानानन्तरं पुनः किमपि कार्यं यत्किमपि प्राप्नोति यणगुण दीर्घ विद्या वृद्ध्यादिकं तत्सर्वं न भविष्यति। उदाहरणं पश्यन्तु। इदानीं चक्री अग्रे अत्र चक्रम अस्ति, अस्य असौ चक्री, चक्री अग्रे अत्र। अस्याम् अवस्थायाम् इकोयणचित्यनेन सूत्रेण यणादेशः अत्र यणादेशस्य प्राप्तिर्वर्तते। परन्तु सूत्रमेतत् पदान्तम् इकं दृष्ट्वा असवर्णम् अचं च उत्तरे दृष्ट्वा सूत्रमेतत् प्रवृत्तिम् अर्हति। चक्री इत्यत्र यो हि ईकारः इक् वर्तते स पदान्तेऽप्यस्ति। ततः असवर्णः अच् अत्र इत्यत्र अत्र शब्द घटकीभूतस्य अकारस्य उत्तरे सत्याम् असवर्णात्मकः अच् वर्णः अपि अकारः अत्र वर्तते। अतः सूत्रमेतत् अस्मिन् प्रयोगे अत्र संघटते। अनेन सूत्रेण अत्र ह्रस्वः क्रियते। ह्रस्वविधानानन्तरं चक्रि अत्र एषा स्थितिर् आगता। अस्यां स्थितौ ह्रस्वविधानानन्तरम् इकोयणचित् सूत्रम् इकोयणचित् एतत् सूत्रं यत् पूर्वस्मादेव प्राप्तमासीत् तदेव पुनः प्राप्नोति। कृताकृत प्रसंगित्वं नित्यत्वं ह्रस्व विधानात् प्रागपि यण प्राप्तिर् अह्रस्व विधानानन्तरमपि यण प्राप्तिर्। अतः ह्रस्वे कृते ह्रस्वे च अकृते
कृताकृत प्रसंगित्वात् नित्यत्वं तस्य सूत्रस्य वर्तते। अतः तत् सूत्रं पुनः अत्र यणादेशं कर्तुम् आयाति। परन्तु ह्रस्वविधान सामर्थ्यात् अत्र यणादेशो न भवति इति ग्रंथकारस्य अभिप्रायः। तत्र यदि पुनः यणादेशस्य स्थितिरागमिष्यति, यणादेशो भविष्यति, तर्हि ह्रस्वविधानम् एव निरर्थकं भविष्यति, ह्रस्वविधानमेव व्यर्थतां यास्यति। तद् ह्रस्वविधानं व्यर्थतां न यायात्। अतः अत्र एकोणचित् सूत्रं नायाति, यणादेशं कर्तुं नायाति इति ग्रंथकारस्य हृदयः। तत्र सूत्रकारस्तु चकारोल्लेखात् सूत्रकारः अत्र चकारम् अपि पदम् अत्र योजयति सूत्रे। अतः तस्मात् तेन चकारेण प्रकृत्या इति पदस्य अनुवृत्तिरायाति। अतः ह्रस्वः यो हि जातः स प्रकृतिभावं प्राप्नोतु इति तदर्थम् अत्र चकारग्रहणम् इति सूत्रकारस्य अभिप्रायः। परन्तु महाभाष्यकारेण भगवता पतञ्जलिना महाभाष्ये चकारमेतत् प्रत्याख्यातम्। चकारस्य नास्ति आवश्यकता। यदर्थं चकारग्रहणं क्रियते सूत्रेऽस्मिन् तत् प्रयोजनं तु ह्रस्वविधान सामर्थ्यादेव सिद्धं भवति। अतः ह्रस्वविधानस्य नास्ति आवश्यकता। इत्येवं रीत्या महाभाष्यकारः भगवान् पतञ्जलिः चकारग्रहणस्य प्रत्याख्यानं करोति। अतः अत्र रूपद्वयं जातं। ह्रस्वावस्थायां चक्रि अत्र इति रूपं, ह्रस्वाभावदशायां यदा ह्रस्वः खलु विकल्पेन भवति, ह्रस्वाभावदशायाम् इगोणिचित्तेन सूत्रेण यणादेशः क्रियते। अतः चक्रियत्र इत्यपि रूपम् आहत्य रूपद्वयम् अत्र संजातम्। हरि एतौ इत्यत्र सूत्रमेतत् इको सवर्णे साकल्यस्य ह्रस्वश्चेत् सूत्रम् अत्रापि प्राप्नोति। परत्वात् यतोहि अन्यत्र लब्धावकाशः तत्र हरिएतौ इत्यत्र एकोणचित् सूत्रम् अन्यत्र लब्धावकाशः। अथ च यत् प्रगृहीसंज्ञा विधायकं सूत्रं वर्तते ईदुद्दे द्विवचनं प्रगृह्यम्। अथ च तां प्रगृहीसंज्ञाम् आश्रित्य पुल्तप्रगृह्याच् नित्यम् इति सूत्रमपि अन्यत्र अन्यस्मिन् प्रयोगे एदन्ते तत्र ऊदन्तेपि चरितार्थः। परन्तु अत्र हरिहेतु इत्यत्र उभयोः प्राप्ति वर्तते। अतः परत्वात् इको सवर्णे साकल्यस्य ह्रस्वश्च इति सूत्रमेव यथा भवेत् तत्र विप्रच्छेदे परं कार्यम्। अतः तत् प्राप्तिर्न भवेत्। एतदर्थं नित्यग्रहणम् इति तत्र पुल्तप्रगृह्याच् नित्यम् इत्यत्र नित्यग्रहणं किमर्थं कृतम् इति टीका ग्रन्थेषु लिखितं वर्तते, प्रौढमनोरमादि ग्रन्थेषु। अतः गुरुजी अत्र गुरुजी तत् क्लिष्टताम् अनुभूय मया सा स्थितिः अत्र न वर्णिता। अतः पुनः अनन्तरं कदाचित् चर्चयामः, तस्य कृते चर्चा नास्ति। मूलग्रन्थः इदानीम् अत्र मया यथा ग्रन्थकारेण अत्र मूलग्रन्थः लिखितः स ग्रन्थः एव अत्र मया प्रतिपादितः। अस्तु, चक्रियत्र इति जातं। पदान्ता इति किम्? गुरुजी इत्यत्र पदान्ता इति किं? पदान्ता इत्यस्य पदस्य पदकृत्यम् इदानीं प्रस्तौमः। पदान्ता इति पदस्य पदकृत्यम् अत्र अभिप्रायं किमिति तस्य एव विवेचनं क्रियते।
गौर्यौ इति द्वितीयं गौर्यौ इति द्वितीयं पदम् अस्ति उदाहरणात्मकं गौर्यौ। गौरी अग्रे औ इत्यत्र असवर्णे अचि उत्तरे सत्यां सति अत्र ह्रस्व समुचितः प्रकृतिभावः अत्र भवेत्। अतः तदर्थं पदान्तः इति पदं तत्र सूत्रे ततः एङः पदान्तादति इति सूत्रात् अनुवृत्तं यत् पदान्तादिति पदं वर्तते तस्य आवश्यकता अत्र गौर्यौ इत्यस्मिन् उदाहरणे दृश्यते। गौरी अग्रे औ इत्यस्याम् अवस्थायां गौरी इत्यत्र ऋकारोत्तरवर्ती यः इक् वर्तते तस्य पदान्तत्वं नास्ति, अर्थात् तत्र तस्य पदसंज्ञा न भवति। अपदान्तत्वात् तत्र ह्रस्व विधानं न भवति, अतः पदान्तग्रहणम् आवश्यकम्। यत्र पदान्ते इक् भविष्यति पदान्तस्य इकः ह्रस्व विधानं भविष्यति। अत्र गौरी औ इत्यत्र ऋकारोत्तरवर्ती यः ईकारः वर्तते स इक् तु अस्ति परन्तु पदान्ते नास्ति, अतः पदान्तत्वाभावात् अत्र ह्रस्वो न भवति। अतः इकोणिचित्यनेन इणादेशं कृत्वा गौर्यौ इति रूपं गौर्यौ इति प्रत्युदाहरणं सङ्गच्छते। अनन्तरम् एकं वाक्यम् आगच्छति न समासे इति वार्तिकम् अस्ति, वार्तिकं वाक्यं वर्तते। समासे अयं प्रकृतिभावो न भवति। ह्रस्व समुचितः प्रकृतिभावः एको श्रवणे साकल्यस्य ह्रस्वच्छेत्तिनेन सूत्रेण यो हि प्रकृतिभावः क्रियते सः समासे न भवति। अर्थात् ह्रस्वोऽपि न भवति, ह्रस्व समुचितः प्रकृतिभावोऽपि न भवति। यथा वाप्यस्व इत्यत्र पश्यन्तु, वाप्याम् अस्वः वाप्यस्वः अत्र समासः जातः। समासदशायाम् अन्तर्वर्तिनीं विभक्तिमाश्रित्य वापी पकारोत्तरवर्तिनः इकारस्य पदान्तत्वं वर्तते। अतः पदान्त इकः पदान्तत्वम् अपि अस्ति, इक् तु इकारः अस्त्येव, तथा अचि उत्तरे अपि वर्तते। अतः अत्र एकोसवर्णे साकल्यस्य ह्रस्वच्छेत्तिनेन सूत्रेण ह्रस्व समुचितस्य प्रकृतिभावस्य प्राप्तिर्वर्तते। तस्य निषेधार्थं वार्तिकवचनमेतत् न समासे इति वार्तिककारेण लिखितं। यत् समासे असवर्णे अचि उत्तरे सत्यपि पदान्तस्य इकः प्रकृतिभावः ह्रस्व समुचितः प्रकृतिभावो न भविष्यति। अतः अत्र वाप्यस्व इत्यत्र न समासे इति वार्तिकस्य निषेधात्मकं यत् कार्यं वर्तते तदनुसारम् अत्र प्रक्रिया संजाता, ह्रस्व समुचितः प्रकृतिभावो न जातः। अतः एकोणिचित्यनेन सूत्रेण आदेशे कृते सति वाप्यस्व इति शब्दस्य प्रयोगस्य सिद्धिर्भवति। सिति च इति द्वितीयं वार्तिकवचनं वर्तते अत्रैव। सितिपरे तदापि ह्रस्व समुचितः प्रकृतिभावो न भवति। उदाहरणं वर्तते पार्श्वं, पर्श्वाणस् वक्तव्यः। एकं वार्तिकं वर्तते, अणस् प्रत्ययः सित् वर्तते, अतः सिति अपि अयं प्रकृतिभावो न भवति, ह्रस्व समुचितः प्रकृतिभावो न भवति। परशु परशूनां समूहः पार्श्वम्, अनया रीत्या पार्श्वम् इत्यत्र परशु शब्दात् णस् प्रत्ययः आदिवृद्धि परशु अस्। अत्र अस्याम् अवस्थायाम् अस् इत्यत्र यः अकारः वर्तते सः सित् अस्ति, तत्र सकारस्य इत्संज्ञा भवति सिति च। अतः अत्र कश्चित् एवं नाशङ्केते
यत् अत्र तु भसंज्ञा भविष्यति अणस् इत्यत्र अस् इति अजादि प्रत्ययोत्तरे सति यशिभम् इत्यनेन भसंज्ञा भविष्यति पदान्तत्वमेव नास्ति अतः हर्ष समुचितः प्रकृतिभावः एव न प्राप्नोति तर्हि तत्र सूत्रं वर्तते सिति च तेन सूत्रेण अत्र पदसंज्ञा क्रियते अतः सिति च इति वचनात् भसंज्ञायाः बाधः पदसंज्ञा वर्तते अतः पदान्तत्वमपि अस्ति परशु इत्यस्य अतः पदान्तत्वमपि अस्ति इक्त्वं स्वतः एव वर्तते अतः अत्र असवर्णे अचि अणस् इत्य प्रत्ययस्य यो हि अकारः असवर्णः अकारः वर्तते तस्य अकारस्य अचि उत्तरे सत्याम् अत्र ह्रस्व समुचितः प्रकृतिभावः प्राप्नोति तं प्रकृतिभावम् अत्र बाधते अनेन वार्तिकवचनेन तस्य प्रकृतिभावस्य ह्रस्व समुचितस्य प्रकृतिभावस्य बाधः क्रियते सिति च इति अतः यणादेशे कृते सति पार्श्वमिति रूपं भवति प्रकृतिभावो अत्र न भवति इति काचित् वर्तते परंपरा तत्र व्याख्या ग्रंथेषु किमर्थम् अत्र सिद्ध्यति सूत्रस्य आवश्यकता भसंज्ञा भविष्यति तर्हि सूत्रं वर्तते सिद्धि च इति अतः तेन सूत्रेण पदसंज्ञा विधायकेन सूत्रेण भसंज्ञाया बाधः भविष्यति अतः पदत्वं पदान्तत्वं तत्र अस्त्येव अस्तु सूत्रमेतद् व्याख्यातं ऋत्यकः इति सूत्रम् आगतम् एतत् सूत्रमपि सरलं सामान्यं सूत्रं वर्तते ऋति परे पदान्तस्य अकः प्राग्वत् भवति अने ह्रस्वसमुचितः प्रकृतिभावो भवति ब्रह्मा अग्रे ऋषि इत्यस्याम् अवस्थायाम् आद्गुण इत्यनेन सूत्रेण गुणादेशः प्राप्नोति तं गुणादेशं बाधयितुम् अत्र प्रकृतिभावो यथा भवेत् ऋत्यकः पदान्तस्य अकः प्रकृतिभावः ह्रस्वः भवेत् ऋति परे अतः अत्र ब्रह्मा अग्रे ऋषिः अत्र एकोसवर्णे साकल्यस्य ह्रस्वश्चेत्यनेन सूत्रेण ह्रस्वसमुचितः प्रकृतिभावः भवितुं नार्हति अतः अनेन सूत्रेण अत्र ह्रस्वः क्रियते ह्रस्वानन्तरं पुनः आद्गुणः इत्यनेन सूत्रेण गुणादेशो न क्रियते ह्रस्वविधान सामर्थ्यात् न स्वरसन्धिः अतः ब्रह्म ऋषि इति एकं वाक्यं यदा च सूत्रमेतत् विकल्पेन प्राप्नोति कार्यं करोति ह्रस्वसमुचित प्रकृतिभावं शास्ति यतः पाक्षिके यदा प्रकृतिभावो ह्रस्वः न भवति तदा आद्गुणः इत्यनेन सूत्रेण गुणादेशे कृते ब्रह्मर्षि इति प्रयोगस्य सिद्धिर्भवति अत्रापि पदान्ता इत्येव पदान्तात् इति पदस्य अनुवृत्तिः अत्राप्यायाति अर्थात् पदान्तस्य अकः एव ह्रस्वादेशः अतः पदान्ता इत्येव इति ग्रन्थकारः तत्र लिखति अन्यथा आर्च्छत् इति प्रयोगस्य सिद्धिर्न भविष्यति आ अग्रे ऋच्छत् अत्र ऋगतौ धातौ वर्तते लुङ् लकारे यद्वा लङ् लकारे उभयत्र आड्जादीनाम् इत्यनेन आडागमे कृते सति आटश्चेत्यनेन आर् इति वृद्धिः क्रियते तदा आर्च्छत् लङ् लकारस्य इदं रूपं वर्तते तो आ अग्रे ऋच्छत् अत्र इतश्चेत्यनेन ति इत्यस्य ति प्रत्ययस्य इकारस्य इतश्चेत्यनेन सूत्रेण इकार लोपः क्रियते आ अग्रे ऋच्छत् अस्याम् अवस्थायाम् अत्र आकारस्य अकः पदान्तत्वाभावात् अत्र ऋत्यकः इत्यनेन सूत्रेण प्रकृतिभावो न क्रियते पदान्तस्य अकः एव प्रकृतिभावः क्रियते अत्र अक्त्वं तु अस्ति परन्तु पदान्तत्वं नास्ति अतः पदान्तस्य अकः एव ह्रस्वसमुचितः प्रकृतिभावो भवति अत्र तस्मात् कारणात् पदान्तत्वाभावात्
अत्र ह्रस्व समुचितः प्रकृतिभावोऽपि न भविष्यति तर्हि अत्र आटश्च इत्यनेन सूत्रेण वृद्धि एकादेशे कृते सति आर्छत् इति प्रयोगः भवति। समासे प्यं प्रकृतिभावः अयमपि प्रकृतिभावः समासे भी न भवति। यथा पूर्वः यो ह्रस्व समुचितः प्रकृतिभावः वर्तते इको सवर्णे साकल्ये ह्रस्वश्च तत्रापि न समासे इति वार्तिकवाक्यं वर्तते तदेव वार्तिकवाक्यम् अत्रापि योजनीयम्। यत् एतत् सूत्रम् अपि समासे ह्रस्व समुचित प्रकृतिभावं कर्तुं न शक्नुयात्। तेन सप्त ऋषीणाम् और सप्तर्षीणाम् इति समासे प्ययं प्रकृतिभावः। अतः सप्त चिते ऋषयः इति सप्तर्षयः तेषां सप्तर्षीणाम् अत्र सप्त अग्रे ऋषीणाम् अस्याम् अवस्थायाम् अनेन सूत्रेण प्रकृतिभावः क्रियते। सप्त ऋषीणाम् अत्र समासत्वात् न समासे इत्यनेन सूत्रेण वार्तिकवचनेन अत्र आद्गुणः इत्यनेन सूत्रेण यो हि गुणादेशः प्राप्नोति तस्य निषेधः क्रियते। सप्त ऋषीणाम् और यदा नैतत् सूत्रं प्रवर्तते तदा गुणे कृते सति सप्तर्षीणाम् इति प्रयोगद्वयम् अत्र संजातम्। सप्तर्षीणाम् इत्यत्र दिक्संख्ये संज्ञायाम् इत्यनेन सूत्रेण अत्र समासः भवति। अस्तु तत्र प्रकृतिभावपक्षे सप्त ऋषीणाम् इति प्रयोगः और प्रकृत्यभावपक्षे सप्तर्षीणाम् इति प्रयोगः आद्गुणः इत्यनेन गुणे रपरत्वे कृते सति सप्तर्षीणाम् इति प्रयोगः सम्पद्यते। अस्तु अद्य जाता एषा कक्षा परिपूर्णा जाता पाठोऽपि जातः। अग्रे नवीनं किमपि प्रकरण विशेषम् आगमिष्यति अतः अत्रैव एषा कक्षा अद्य परिसमाप्यते। इदानीं भवन्तः सर्वे स्वकीयं प्रश्नादिकं कर्तुं शक्नुवन्ति। मम एका जिज्ञासा। हाँ हाँ महाराज बोलिए। गुरुजी आपने बोला था इंद्रिय च, वो जो इंद्रिय च है वो जो अभंग होता है वो नित्य होता है, तो मान लीजिए तो उधर ही तो नित्यम देना चाहिए था। इंद्रिय च नित्यम, ये मान लीजिए पूतो प्रगिज्या अचि नित्यम, इधर क्यों नित्यम दिया? बाद में क्यों नित्यम दिया? वो पहले नित्यम देना था, उसका अनुवृत्ति होता था, झमेला हट जाता था। महाराज देखिए महाराज ऐसा है, इसकी चर्चा हम उस दिन भी कर चुके थे कि इंद्रिय सूत्र की आवश्यकता क्या है। आपका प्रश्न था वहां पर कि इंद्रिय सूत्र की क्या जरूरत है, तो व्यवस्थित विभाषा बना करके काम चला लेते। व्यवस्थित विभाषा बना करके जैसे गवाक्षा में काम चलाया वैसे ही यहाँ गवेंद्र में भी काम चला लेते ना। तो अब आपने बताया था गुरुजी ये वो नित्यम के लिए जो वो होना ही है, तो मान लीजिए नित्यम करना है तो इधर बाद देखिए ठीक उसका बाद ही जो सूत्र है वो 24 सूत्र है, ये 25 सूत्र है, तो उसमें भी नित्यम देना था। इंद्रिय च नित्यम और मान लीजिए उससे अनुवृत्ति आ गया प्लूतो प्रगिज्या अच्छी, और बस नित्यम उधर से अनुवृत्ति होता था। नित्यम पहले देना था, नित्यम उधर से आना था। नित्यम पहले नहीं देखिए 24 में नित्यम नहीं देगा, 25 में नित्यम क्यों दिया? आप ये कह रहे हैं कि नित्यम पद की का अनुवृत्ति न होकर के इधर से अपकर्षण हो जाता है पूर्व सूत्र में। पूर्व सूत्र में नित्यम देना था। मेरा कहना है सूत्र का सूत्र एवं बहुत इंद्रिय च इंद्रिय च नित्यम ऐसा कर दीजिए, और प्लूतो प्रगिज्या अचि उसमें नित्यम को अनुवृत्ति लाइए। तो उत्तर सूत्र से पूर्व सूत्र में अपकर्षण हो जाता है। सुनिए, आप जैसे जिस तरह से कह रहे हैं उत्तर सूत्र है उत्तर प्रक्रिया नित्यम और पूर्व सूत्र है इंद्रिय च, तो पूर्व सूत्र में उत्तर सूत्र से नित्यम पद का अपकर्षण हो जाएगा
तो इंद्र पर रहते नित्य ही अवंग आदेश हो, ऐसा ना अर्थ ना निकल ना जाएगा। ना ना गुरु जी, मैं ऐसा नहीं बोला। मेरा कहना है, मान हाँ लीजिए सूत्र एवं वस्तु इंद्रिय च नित्यम, उसका बाद मान लीजिए द्वितीय जो सूत्र होगा, उसका जो बाद सूत्र होगा वो होगा जो प्लूतो प्रकृति अची, उसमें नित्यम पद हाँ नहीं चाहिए, क्योंकि वो जो हाँ पहले हाँ सूत्र में तो नित्यम दिया, उससे नित्यम हम लोग खींच लेंगे। हाँ हाँ ठीक मेरा है। कहना है ये नित्यम इधर क्यों दिया, तो मैंने कुछ तो इसका तो नियम तो होगा ना, क्योंकि मान लीजिए वो मुनि बहुत है ना, हाँ वो कुछ कुछ बहुत सोच समझ के दिया कि इंद्रिय च नित्यम में नहीं दिया, प्लूतो प्रज्ञा च वची में नित्यम दिया। वो नित्यम पहले दे सकता था, उसका बाद फॉलोइंग सूत्र में, बाद सूत्र में तो नित्यम आ सकता था। वो उधर नित्यम ना दे इधर नित्यम दिया, ये क्यों, ये तो कुछ तो कारण तो होगा। वही हाँ हम वही कारण है। जिज्ञासा, वही जिज्ञासा हाँ है हाँ ना। मैं तो हाँ हाँ छात्र हूँ बिल्कुल ना, सही मेरा है। तो जिज्ञासा होगा ही तो गुरु जी। नहीं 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 नहीं, आप बिल्कुल सही कह रहे हैं। सुनिए, ये ऐसा क्यों किया ग्रंथकार ने, वहां नित्यम न दे करके यहाँ पर ला करके नित्यम दिया। तो इस नित्यम के पीछे ये जो हृदय समुचित प्रतिभाव जो होता है वह विकल्प से होता है। आप देखिए, हृदय समुचित प्रतिभाव होने वाला जो सूत्र है बिल्कुल उसके हाँ, पृथक प्रज्ञा नित्यम के तुरंत बाद ही वह सूत्र है। तो यह सूत्र उसको पृथक इसीलिए प्रज्ञा दिया नित्यम को। जैसे उसका बाद भी नित्यम का ना अनुवृत्ति हो। एक बार अनुवृत्ति चालू हो जाएगा तो उसमें हो जाएगा, इसीलिए वो ये प्रबाद बात करने के लिए वो बीच में ही नित्यम दे दिया। हाँ हाँ हाँ, ये नहीं वही तो मैं बता था, ये नहीं देता था तो मान लीजिए वो इधर आएगा, उसका मान लीजिए इको सवर्ण सकल में उसका भी नित्यम चला जाएगा, इसीलिए बिल्कुल उसको बिल्कुल जैसे ना जाए, इसीलिए बीच में दे दिया, यही बात ना। बिल्कुल बिल्कुल। हाँ हाँ यही यही बात है, क्योंकि यही हृदय देखिए समुचित देखिए, माने प्रतिभाव। भगवान पाणिनि ही इसीलिए वो भगवान है। हम लोग तो मान लीजिए आम आदमी, इसीलिए हो जो मान लीजिए हर वर्ण हर पद ये सोच समझ के देता है। हाँ हाँ वही हृदय समुचित प्रतिभाव की बात है। वह जो हृदय समुचित प्रतिभाव है ना, वो परत्वाद बांधता है। पुत्र प्रज्ञा नित्यम सूत्र पूर्व है और हृदय समुचित प्रतिभाव पर है। तो परत्वाद वह पूर्व सूत्र को बांध लेता। पूर्व सूत्र जो है पुत्र प्रज्ञा नित्यम है, तो वो सूत्र प्रतिबद्ध हो जाता। तो विकल्प से रस समुचित प्रतिभा होने लगता। हरि ये तो हरि ये तो इस अवस्था में रस समुचित प्रतिभा होने लगता। तो समस्या खड़ी हो जाती। अतः हम्म, भगवान पाणिनि ने नित्यम पद का प्रयोग यहीं पर ही किया, इसी सूत्र में किया, इंद्रिय में नहीं किया। नहीं हम्म, तो आप ठीक कह रहे थे कि इंद्रिय में सूत्र में ही इंद्रिय नित्यम सूत्र बना देते और वहां से अनुवृत्ति लेके आ जाते। परंतु वहां रस समुचित प्रतिभाव को कैसे रोकते, उसकी एक समस्या हम्म, थी। उसको दे रोकने दिया, के लिए शायद भगवान वो दे पाणिनि दिया, ने ऐसा किया होगा। दे दिए ऐसी हम कितना कल्पना माने करते हैं। कितना मान लीजिए प्रज्ञा चक्षु है, बाप रे बाप, उफ। वो ऋषि थे और हाँ, वो बहुत कुछ वही तो, भूत भविष्य वर्तमान सब इसीलिए जानते जो हैं। व्याकरण चर्चा करेगा ना वो दूसरा कुछ नहीं सोचेगा, वो खाली व्याकरण की चर्चा ही करेगा। ये कितना ही बिल्कुल। मधुर है, मान लीजिए और वो इतना मधुर। आपका जो आपका जो प्रश्न था, प्रारंभिक प्रश्न था कि कृष्ण हम्म। के वो शूद्र वाली बात। हाँ, वो बाद में उठेगा, क्योंकि मान लीजिए एक सूत्र है ना, जो वो अशूद्रे, क्योंकि मान जो हाँ हाँ प्रत्युवादे अशूद्रे, तो वो कल आएगा। प्रत्युवादे अशूद्रे, तो मान लीजिए ये जो कृष्ण है, ये कौन है, ये अब्राह्मण है, अशूद्र है, अशूद्र मतलब ये शूद्र भिन्न, शूद्रेतर है। तो मान लीजिए भगवान तो मान लीजिए वो तो शूद्र भी है, ब्राह्मण भी है, सब कुछ है। वो कृष्ण कौन होता है, वो मान लीजिए वो शूद्र होता है ना अशूद्र होता है। तो हाँ मान इस लीजिए पर कल आप चर्चा मान करेंगे। लिया, मान लीजिए वो अशूद्र होता है, तो मान लीजिए इसका मतलब है, मान लीजिए उसका तो समझे, उसका जो सबका ऊपर जो अधिकार है तो अधिकार तो घट जाएगा, कि वो भी उसका भी मान कल लीजिए जाति होगा, मान लीजिए उसका भी मान लीजिए उसका ब्राह्मण क्षत्रिय वैश्य शूद्र ऐसा होगा, तो कैसे होगा, इसीलिए मैंने पूछा जो वो कौन है। वो ये, यहाँ आपके इस प्रश्न का उत्तर कल देंगे, कल पाठ चलेगा, इसी पर ही हाँ ठीक चर्चा है, होगी। ठीक है, मैं बहुत मान लीजिए मैं तो अपेक्षा करता हूँ कब कब शुरू होगा, कब शुरू होगा। ठीक है। हाँ ठीक है बहुत अच्छा। और कोई प्रश्न है किसी का? बहुत अच्छा। आज एक कक्षा यहीं पूर्ण करते हैं और कल पुनः मिलेंगे 9 बजे।